महर्षि सुवर्णरजतस्रजां छत्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः ताम आवह जातवेदो लक्ष्मीर्वनभगामिनीं यस्यां हिरण्यं विन्देयं कामसम्पुरुषाणः अस्वदा प्रमोदिनीं श्रियं देवानां भाद्रां ज्वलन्तीं तीर्थामेव जुष्टामुदारां तां पद्मनेमीं शरणं प्रपद्ये अलक्ष्मीर्मे दत्तां स्वामिने आदित्यवर्णे तपसोऽधिजातो वनस्पति तव विलक्ष्मीः उपेतो मां मे कुले मातरं पद्माश्रां यः कर्णिर्यष्टि सुवर्णप्रकामिनी यस्यां हिरण्यप्रभूतं गावो दस्सुतां दिन्देयं पुरुषाणः यासु दीपयतो भूत्वा जुह्याना जवन्वः सूक्तां पञ्चदशसहस्रासि कामः शततं जपेत् प्रदक्षिणाम् ॐ यानि कानि च पापानि जन्मार्था कृतानि च तानि प्रदस्यानि प्रदक्षिणायां पदे पदे ॐ यानि कानि च पापानि जन्मार्था कृतानि च तानि प्रदस्यानि प्रदक्षिणायां पदे पदे ॐ यानि कानि च पापानि जन्मार्था कृतानि च तानि प्रदस्यानि प्रदक्षिणायां पदे पदे ॐ विस्वादो मृगो विस्वादो बाहुरुदविस्वादस्तात् सम्बाहुव्यं धमस सम्बद्रभ्यावा भूमिं